श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। न विनश्येत् कथं कार्यं न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् वैक्लव्यं न कथं भवेत्। न विनश्येत् कथं कार्यं न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् वैक्लव्यं न कथं भवेत्। लङ्घनं च समुद्रस्य लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा कथं नु न भवेत् वृथा। लङ्घनं च समुद्रस्य लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा कथं नु न भवेत् वृथा। न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत्। लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा। मयि दृष्टे तु रक्षोभिः मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः रामस्य विदितात्मनः। मयि दृष्टे तु रक्षोभिः मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः रामस्य विदितात्मनः। भवेद् व्यर्थमिदं कार्यं भवेद् व्यर्थमिदं कार्यं रावणानर्थमिच्छतः रावणानर्थमिच्छतः। भवेद् व्यर्थमिदं कार्यं भवेद् व्यर्थमिदं कार्यं रावणानर्थमिच्छतः रावणानर्थमिच्छतः। मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद् व्यर्थमिदं कार्यं रावणानर्थमिच्छतः। न हि शक्यं क्वचित् स्थातुं न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अविज्ञातेन राक्षसैः। न हि शक्यं क्वचित् स्थातुं न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अविज्ञातेन राक्षसैः। अपि राक्षसरूपेण अपि राक्षसरूपेण किमुतान्येन केनचित् किमुदान्येन केनचित् अपि राक्षसरूपेण अपि राक्षसरूपेण किमुतान्येन केनचित् किमुदान्येन केनचित्। न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुदान्येन केनचित्। वायुरप्यत्र नाज्ञातः वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम चरेदिति मतिर्मम। वायुरप्यत्र नाज्ञातः वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम चरेदिति मतिर्मम। न ह्यस्त्य विदितं किञ्चित् न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् राक्षसानां बलीयसाम्। न ह्यस्त्य विदितं किञ्चित् न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् राक्षसानां बलीयसाम्। वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम। न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम्। इहाहं यदि तिष्ठामि इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः स्वेन रूपेण संवृतः। इहाहं यदि तिष्ठामि इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः स्वेन रूपेण संवृतः। विनाशम् उपयास्यामि विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते भर्तुरर्थश्च हीयते। विनाशम् उपयास्यामि विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते भर्तुरर्थश्च हीयते। इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते। तदहं स्वेन रूपेण तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः रजन्यां ह्रस्वतां गतः
स्वेन रूपेण तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः रजन्यां ह्रस्वतां गतः लङ्काम् अभिगमिष्यामि लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये राघवस्यार्थसिद्धये लङ्काम् अभिगमिष्यामि लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये राघवस्यार्थसिद्धये तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् प्रविश्य सुदुरासदाम् रावणस्य पुरीं रात्रौ रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् द्रक्ष्यामि जनकात्मजाम् विचिन्वन् भवनं सर्वम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् द्रक्ष्यामि जनकात्मजाम् रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः सूर्यस्यास्तमयं कपिः इति सञ्चिन्त्य हनुमान् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः आचकाङ्क्षे तदा वीरो आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः देहं संक्षिप्य मारुतिः सूर्ये चास्तं गते रात्रौ सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः बभूवाद्भुतदर्शनः वृषदंशकमात्रः सन् वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः बभूवाद्भुतदर्शनः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् तूर्णमुत्प्लुत्य वीर्यवान् प्रदोषकाले हनुमान् प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्याम् प्रविवेश पुरीं रम्याम् सुविभक्त महापथाम् सुविभक्त महापदाम् प्रविवेश पुरीं रम्याम् प्रविवेश पुरीं रम्याम् सुविभक्त महापथाम् सुविभक्त महापदाम् प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्याम् सुविभक्त महापदाम् प्रासादमाला वितताम् प्रासादमाला वितताम् स्तम्भै काञ्चन राजतैः स्तम्भै काञ्चन राजतैः प्रासादमाला वितताम् प्रासादमाला वितताम् स्तम्भै काञ्चन राजतैः स्तम्भै काञ्चन राजतैः शातकुम्भमयैर्जालैः शातकुम्भमये जालैः गन्धर्वनगरोपमाम् गन्धर्वनगरोपमाम् शात
शातकुम्भमयैर्जालैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमा गन्धर्वनगरोपमां प्रासादमाला विदतां सम्भै काञ्चनराजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमा सप्तभौमाष्टभौमैश्च सप्तभौमाष्टभौमैश्च सददर्श महापुरीं सददर्श महापुरीं सप्तभौमाष्टभौमैश्च सप्तभौमाष्टभौमैश्च सददर्श महापुरीं सददर्श महापुरीं तलैस्फाटिकसङ्कीर्णैः तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः कार्तस्वरविभूषितैः तलैस्फाटिकसङ्कीर्णैः तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः कार्तस्वरविभूषितैः सप्तभौमाष्टभौमैश्च सददर्श महापुरीं तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः मुक्ताजालविराजितैः वैडूर्यमणिचित्रैश्च वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः मुक्ताजालविराजितैः तलैशुशुभिरेतानि तलैशुशुभिरेतानि भवनान्यत्र रक्षसां भवनान्यत्र रक्षसां तलैशुशुभिरेतानि तलैशुशुभिरेतानि भवनान्यत्र रक्षसां भवनान्यत्र रक्षसां वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः तलैशुशुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि काञ्चनानि विचित्राणि तोरणानि च रक्षसां तोरणानि च रक्षसां काञ्चनानि विचित्राणि काञ्चनानि विचित्राणि तोरणानि च रक्षसां तोरणानि च रक्षसां लङ्कामुद्योतयामासुः लङ्कामुद्योतयामासुः सर्वतः समलङ्कृतां सर्वतः समलङ्कृतां लङ्कामुद्योतयामासुः लङ्कामुद्योतयामासुः सर्वतः समलङ्कृतां सर्वतः समलङ्कृतां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्याम् अद्भुताकाराम् अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः दृष्ट्वा लङ्का महाकपिः अचिन्त्याम् अद्भुताकाराम् अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः दृष्ट्वा लङ्का महाकपिः आसीद् विषण्णो हृष्टश्च आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः आसीद् विषण्णो हृष्टश्च आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डरो विद्धविमानमालिनीम् स पाण्डरो विद्धविमानमालिनीम् महार्घजाम्बूनदजालतोरणाम् महार्घजाम्बूनदजालतोरणाम् स पाण्डरोद्विद्धविमानमालिनीम् स पाण्डरोद्विद्धविमानमालिनीम् महार्घजाम्बूनदजालतोरणाम् महार्घजाम्बूनदजालतोरणाम्
यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् सपाटरोद्विग्धविमानमालिनीं महागजाम्बूनदजालतोरणाम् यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे निशागमप्रतीक्षा नाम द्वितीयः सर्गः श्रीहरये नमः जानकीकान्तस्मरणम् जय जय राम राम।